ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य संज्ञाप्रकरणे वयं वर्तामहे। संज्ञाप्रकरणे अस्मिन् तत्र गतपाठे अस्माभिः क्रमशः एते विषयाः पठिताः। तत्र व्यञ्जनेषु स्वरेषु व्यञ्जनेषु च मिथः उच्चारणस्थानसाम्यात् अपि च आभ्यन्तरप्रयत्नसाम्यात् तत्र अकारादीनां हकारादिभिः सह सावर्ण्यं भवति। अतः अकारादीनां तत्र हकारादिभिः अकारादयः तत्र हकारादीनामपि ग्रहणं कुर्वन्ति इति कृत्वा तत्र यणादिकं कार्यं न भवति। दधि शीतलं दधि हरति शीतलं दधि इत्यस्य हरति शीतलम् इत्यादिषु परेषु इति एतद्विचारसम्बद्धः अवशिष्टः विचारः अस्माभिः कृतः व्याख्यात्रा यः उक्तः। तत्रैव व्याख्यात्रा प्रौढग्रन्थस्य अपि कश्चन विचारः अत्र किञ्चित् स्पृष्टः। नाम अत्र निरूढलक्षणया तत्र अकारादिभिः हकारादीनां ग्रहणं क्रियते, अथवा अकारादीनां तत्र उच्चारणे सति हकारादीनामपि अच्त्वधर्मस्य प्राप्तिः निरूढलक्षणया भवति। अणुदितसवर्णस्य चाप्रत्ययः इत्यस्य सूत्रस्य तु तत्र प्राधान्यम् उक्तमेव, परन्तु निरूढलक्षण इति सिद्धान्तः अन्ततः स्वीकृतः। परन्तु तादृशस्थितौ अणुदित्सवर्णस्य चाप्रत्ययः इत्यस्य सूत्रस्य का गतिः इति तु पूर्णतया स्पष्टता न कृता। तदर्थञ्च अस्माभिः भवतां कृते श्रोतॄणां कृते अयं परामर्शः दत्तः यत् अयं विषयः प्रौढग्रन्थस्थः वर्तते। प्रौढमनोरमा इत्याख्ये ग्रन्थे एव तत्र गत्वा द्रष्टव्यः। सद्यः तु अकारादयः स्वदीर्घादीनां यथा ग्रहणं कुर्वन्ति तद्वदेव हकारादीनामपि ग्रहणं कुर्वन्ति। ग्रहणबलाच्च तेषाम् अच्त्वं भवति इति अयं कश्चन विषयः तत्र विचारितः। अस्मिंश्च अंशे अस्माभिः सुष्ठुश्रवणं कृतम्। अधिकस्पष्टतार्थं तु तत्र प्रौढग्रन्थः एव शरणम्। अत्र तावत् वयम् एतावदेव बुद्धौ स्थापयामः यद् अणुदित्सवर्णस्य इति सूत्रेण एव तत्र अकारादीनां माध्यमेन हकारादीनामपि ग्रहणं भवति स्म। कुतः? सावर्ण्यात्। अतः तत्सावर्ण्यस्य निवारणाय नाज्झलौ इति सूत्रं पठितम्। समीचीनं। ततः परम् अस्माभिः किमिदं ग्रहणकशास्त्रम् इति विचारे सति तत्र अणुदित्सवर्णस्य चाप्रत्ययः इत्यस्य सूत्रस्य आरम्भः कृतः। तस्य च सूत्रस्य अस्माभिः पदच्छेदः कृतः। तत्र विद्यमानानां पदानां विषये परिचयः प्राप्यमाणः अस्ति। तत्र अप्रत्ययः इत्यस्य पदच्छेदः दृष्टः, न प्रत्ययः अप्रत्ययः। तत्र प्रत्ययः इत्यस्य शब्दस्य कः अर्थः इत्येतदर्थं तत्र कस्यचित् विचारस्य अस्माभिः आरम्भः कृतः वर्तते। एतावाञ्च विषयः अस्माभिः गते पाठे 30 पाठे विचारितः। तदधुना प्रकरणस्यास्य 31 पाठः भवति आरब्धः। अस्तु, गते पाठे भवतां कृते उक्तमासीत्, नाम अत्र प्रत्ययः नाम कः? अणुदित्सवर्णस्य चाप्रत्ययः इत्यत्र कश्चन निषेधः उक्तः खलु, अप्रत्ययः।
तत्र अप्रत्ययः इत्यत्रापि नाम न प्रत्ययः अप्रत्ययः इति यः विग्रहः क्रियते तर्हि तत्र प्रत्ययो नाम कः इति अस्माभिः ज्ञातव्यं वर्तते। अतः तस्य स्पष्टता आदौ क्रियमाणा वर्तते। सामान्येन अस्य सूत्रस्य अर्थः कः इति चेत् तादृशः अण् यस्य केनचन सूत्रेण विधानं न कृतं भवति, अपि च यः भवति उदित्, सः अण् अपि च सः उदित् स्वसवर्णवर्णानां ग्रहणं करोति इति। स्वसवर्णवर्णानाम् अपि बोधं कारयति इति, तेषामपि ग्रहणं करोति इति। अतः ग्रहणकशास्त्रमिदं भवति। यथा अण् अयुण् इत्यादिषु सूत्रेषु नाम अयुण् इत्यादि प्रत्याहारे तत्र अकारादारभ्य अण् इति वर्णं यावत् ये वर्णाः वर्तन्ते ते वर्णाः तेषां ये सवर्णवर्णाः वर्तन्ते तेषामपि ग्रहणं कारयन्ति। अत एव अकारे उच्चारिते सति तत्र दीर्घस्यापि अकारस्य ग्रहणं, दीर्घस्यापि आ इत्यस्यापि ग्रहणं भवति, प्लुतस्य अ इत्यस्यापि ग्रहणं भवति इति अस्माभिः सामान्येन अस्य सूत्रस्य अर्थः बुद्धौ स्थापनीयः। एतम् अर्थं च वयं स्थापयितुमपि शक्नुमः एव। कुतः? यतः एतत् सम्बद्धाः बहवः विचाराः दधिहरति इत्यादिषु पठिताः। तत्र कथं सवर्णत्वेन अच्त्वं प्राप्नोति स्म, ततः च अस्माभिः तत्र नाज्झरौ इत्यनेन निषेधः कृतः इति एते सर्वेपि विचाराः अस्माभिः सामान्येन पठिताः। नाम सामान्येन तेषु विचारेषु तत्र सवर्णत्वं केन शास्त्रेण भवति इति अस्माकं परिचयः अस्ति। अधुना तावत् अस्य सूत्रस्य अर्थः सम्यक् अवगन्तव्यः वर्तते इति कृत्वा तत्र अस्मिन् सूत्रे विद्यमानाः सन्ति ये वर्णाः तेषां यानि पदानि अत्र सूत्रे विद्यमानानि वर्तन्ते तेषां पदानाम् अर्थः बोध्यमानः वर्तते। अतः प्रथमायां पङ्क्तौ कश्चन विशेषः भवतां कृते वक्तव्यः इत्युक्तम्। कथं तत्र पङ्क्तिमारब्धवान् नाम प्रत्ययशब्दस्य अणादिप्रत्ययपरत्वे यदादिनामः इदम इष् इत्यादीनां पर्युदासः न स्यात्, पर्युदासः एतेन भवन्तः प्रतिषेधः निषेधः इत्येव अवगच्छन्तु सद्यः। तत्र आगते समये भवतां कृते निषेधस्य अर्थद्वयं बोधयिष्यते। प्रतिषेधः द्विप्रकारकः, प्रसज्यप्रतिषेधः पर्युदासप्रतिषेधश्च। सद्यः भवन्तः पर्युदासः नाम निषेधः, प्रसज्यः नाम इत्यपि कश्चन निषेधः, तच्च अस्माभिः तत्र आगते समये भवतां कृते निश्चयेन बोधयिष्यते। व्याख्याता एव स्वयं बोधयिष्यति क्वचित्। सद्यः प्रकृते पर्युदासः इत्यनेन भवन्तः प्रतिषेधः इति चिन्तयन्तु। तर्हि किं कथयति? त्यदादिनामः इदम इष् इत्यादिनां पर्युदासः न स्यात्। कदा नाम इत्यादिनां निषेधः न स्यात्। निषेधः कस्य कर्तव्यः वर्तते इति चेत् एते स्वसवर्णवर्णानां ग्रहणं न कुर्युः। नाम सूत्रे एते वर्णाः स्वसवर्णवर्णानां ग्रहणं कुर्युः इति अपि विधानम् अस्ति। अपि च तत्र कश्चन निषेधः अपि उक्तः वर्तते। यथा यः तु अभिधीयमानः अण् वर्तते, समीचीनम्। अण् प्रत्याहारे यः वर्णः भवति सः वर्णः यदि केनापि सूत्रेण न विहितः तर्हि सः स्वसवर्णवर्णानां ग्रहणं करोति। उदित् अपि। परन्तु यः तावत् तत्र न नाम तत्र यः विधीयमानः वर्तते, केनचन सूत्रेण कस्यचित् विधानं क्रियमाणं वर्तते, तर्हि सः तु स्वसवर्णानां ग्रहणं न करोति इति। यथा उदाहरणाय वदामि, अय्युण् इत्यादिषु सूत्रेषु अय्युण् इत्यादयः ये वर्णाः वर्तन्ते, एवं किल, तत्र विद्यमानः उदाहरणाय अकारः स्वीकर्तव्यः। सः अकारः
यदि केनापि सूत्रेण न विहितः केनापि रूपेण प्रत्ययरूपेण आगमरूपेण आदेशरूपेण कथञ्चिदपि वा यदि केनापि सूत्रेण सः अकारः न विहितः तर्हि सः अकारः स्वसवर्णिनां ग्रहणं कर्तुं शक्नोति। नाम सः स्वदीर्घस्यापि भेदस्य ग्रहणं कारयति, अपि च प्लुतस्यापि ग्रहणं कारयति। अतः एव वयं तत्र कथयामः अय्युण् इत्यत्र विद्यमानः अकारः दृश्यते तत्र अ इत्येव, परन्तु तस्य 18 भेदानाम् अस्माभिः अवगमनं क्रियते। कुतः? सः अकारः केनापि वृद्धिरादिचित्यतः आरभ्य यानि सूत्राणि वर्तन्ते तैः सूत्रैः तत्र अय्युणसूत्रे केनापि न विहितः वर्तते। तत्र तु साक्षादेव तस्य पाठः कृतः भवति, अतः सः गृह्णाति। परन्तु अस्यां पङ्क्तौ पश्यन्तु, एकं सूत्रं चर्चितवान् एषः त्यदादिनामः इत्यत्र। त्यदादिनामः इत्यनेन किमुच्यते? त्यदादिगणे पठिताः सन्ति ये शब्दाः तेषाम् अ इति अन्तादेशः भवति। उदाहरणमेकं पश्यन्तु, तदा स्पष्टः भवति विषयः। भवतां हस्ते टिप्पणीपुस्तिका स्यात्, लेखनी अपि स्यात्। प्रथमाविभक्तेः एकवचने तद् इति दकारान्तस्य शब्दस्य पुल्लिङ्गे किं रूपं भवति? सः इति रूपं भवति, एवं किल? तत्र मूलप्रातिपदिकं किं भवति, अर्थात् मूलशब्दः कः भवति इति चेत् तद् इति शब्दः भवति। अस्य प्रक्रिया किञ्चित् द्रष्टव्या भवद्भिः। यद्यपि विस्तरेण तु शब्दाधिकारप्रकरणे अस्य शब्दस्य प्रक्रिया ज्ञास्यते, परन्तु अत्र सामान्येन भवद्भिः द्रष्टव्यं। तद् इत्यस्मात् शब्दात् सु इति प्रत्ययः भवति। तद् सु। तदनन्तरम् एतत् सूत्रं यद् वर्तते, किं सूत्रं? त्यदादिनामः। अनेन सूत्रेण तद् इति शब्दः त्यदादिगणे अन्तर्भवति इति कृत्वा तद् इत्यस्य यः द वर्णः वर्तते तस्य द वर्णस्य स्थाने अ इति आदेशः क्रियते। का स्थितिः जायते? त अ सु। ततः त अ अनयोः पररूपं भवति। नाम तकारे विद्यमानः यः अवर्णः, दकारस्य स्थाने च लब्धः यः अवर्णः, अनयोः स्थाने पररूपं भवति। किम् आयाति? त इत्येव आयाति। नाम द्वयोः अकारयोः स्थाने अकारः एव भवति इत्यर्थः। तर्हि अ इत्येव आयाति। तर्हि किं जायते? त सु। तदनन्तरं त इत्यत्र यः त् इति व्यञ्जनं वर्तते तस्य स्थाने स् इति आदेशः भवति। तयोस्सस्सावनन्त्ययोः इति एकं सूत्रम् अग्रे पठिष्यते। बहुद्भिः सद्यः सूत्रं स्मर्तव्यमिति नास्ति, प्रक्रियां स्मरन्तु। त्यदादिनामः इत्यत्र तु अवधानं कुर्वन्तु। तर्हि त इत्यत्र यद्व्यञ्जनं त् इति तस्य स्थाने स इति भवति, अतः स सु। सु इत्यस्य ऋत्वविसर्गादिकं कृत्वा वयम् अन्ते पदं व्यवहरामः सः इति। तर्हि सः इति पदम् एवं निर्मीयते। इदानीम् अत्र प्रक्रियायाम् अस्माभिः तद् सु इत्यवस्थायां दकारस्य स्थाने कः आदेशः कृतः इति चेत् अ इति आदेशः कृतः। सः अ अपि अण एव अस्ति, एवं किल? अतः यदि सः अ अपि अण एव अस्ति, नाम अणप्रत्याहारे अन्तर्भवति। यदि अत्र सूत्रे अण इति कञ्चन प्रत्ययं स्वीकुर्मः, अपि च अप्रत्ययः इति यदुक्तं, न प्रत्ययः अप्रत्ययः इति यदि स्वीकुर्मः तर्हि तत्र त्यदादिनामः इत्यनेन यः अ इति विहितः वर्तते सः अवर्णः अपि स्वस्य सवर्णवर्णानां ग्रहणं कुर्यात्। तर्हि तत्र अपेक्षितः ह्रस्वः अ इति आदेशः, परन्तु सः दीर्घमपि कुर्यात् प्लुतमपि कुर्यात्। तेन सः इति रूपं तु स्यादेव, पक्षे साः सः इत्यादीनि अपि अनिष्टानि रूपाणि स्युः।
तदेव कथयन् प्रत्ययशब्दस्य अणादिप्रत्ययपरत्वे नाम प्रत्ययशब्देन यदि अत्र अण् अच् इत्यादयः प्रत्ययाः गृह्यन्ते तर्हि त्यदादिनामः इदम् इष् इत्यादीनां पर्युदासः न स्यात्। तर्हि त्यदादिनामः इत्यनेन विहितः यः कः विहितः त्यदादिनामः इत्यनेन सूत्रेण अ इति विहितः सः कः वर्तते सः तु आदेशः वर्तते। सः प्रत्ययः नास्ति सः आदेशः अस्ति इति अवगच्छन्तु। एवं किल। तर्हि यदि प्रत्ययशब्देन अण् इत्यादयः प्रत्ययाः गृहीताः प्रत्ययभिन्नाः अ इ इष् इष् इति अग्रिमं सूत्रं तस्यापि उदाहरणं वदिष्यामि। इदम् इष् तत्र इष् इत्यस्य किम् इ इति अवशिष्यते। अ इ इति प्रत्ययभिन्नाः आदेशाः यदि अत्र न गृह्यन्ते न गृह्येरन् यदि तर्हि अवर्णः नाम त्यदादिनामः इत्यत्र अवर्णः यः वर्तते अपि च इष् इत्यत्र यः इ वर्णः वर्तते ते स्वसवर्णिनां ग्रहणं न कुर्वन्ति इति निषेधः तेषां सन्दर्भे न प्रवर्तेत अपि तु प्रत्ययस्य एव कस्यचित् सन्दर्भे प्रवर्तेत। परन्तु सूत्रे निषेधः यः उक्तः वर्तते कः अप्रत्ययः सः निषेधः तत्र कस्य विषये प्रवर्तते इति अस्ति अस्माभिः सम्यक्तया अवगन्तव्यं। नाम तत्र न प्रत्ययः अप्रत्ययः इत्यत्र प्रत्ययः इत्यनेन अण् इत्यादयः प्रत्ययाः न गृहीताः वर्तन्ते परन्तु यत्किमपि शास्त्रे विधीयमानं वर्तते शास्त्रेण यत्किमपि विधीयमानं वर्तते यस्य तत्र विधानं क्रियमाणं वर्तते एवं खलु सः सर्वोऽपि तत्र गृहीतः वर्तते। नाम शास्त्रेण यः कोऽपि आगमः वा अथवा आदेशः वा अथवा प्रत्ययरूपः एव अण् वा यः तत्र गृह्यमाणः वर्तते यः शास्त्रेण विधीयमानः वर्तते सः स्वसवर्णिनां ग्रहणं न करोति इत्यर्थः। तद्भिन्नः तु करोति अयूण इत्यादिषु विद्यमानः अकारः तु करोति। समीचीनम्। अतीव अवधानेन भवद्भिः एषः अत्रत्यः विचारः श्रोतव्यः वर्तते। बकध्यानम् अपेक्षितम् इत्येव कथयामि। सरलः अस्ति विचारः परन्तु एकैकमपि नाम एकापि शृङ्खला मध्यभागात् गता यदि तर्हि आडियो पौस् कृत्वा पृष्ठे गत्वा पुनः शृण्वन्तु इत्येव कथयामि। अस्तु परन्तु अवधानेन शृण्वन्तु यथा एकापि शृङ्खला मध्यभागात् गता तर्हि बोधः न भवति तावदेव। अतः अत्रैव भवतां बुद्धेः सामर्थ्यस्य अथवा बुद्धेः ऐकाग्र्यस्य परीक्षणम्। अस्तु सरलः अस्ति क्लेशो नास्ति। तर्हि किं नाम किं कथयति पङ्क्तिं पुनः पश्यन्तु। प्रत्ययशब्दस्य अणादिप्रत्ययपरत्वे नाम अणादि अण् अच् इत्यादि प्रत्ययपरतया यदि व्यवहारः स्वीक्रियेत प्रत्ययस्य अत्र नाम सामान्याः प्रत्ययाः यथा भवन्ति तद्वद् अत्रापि प्रत्ययस्य एव ग्रहणं क्रियेत क्व अप्रत्ययः इति निषेधः यः उक्तः तर्हि त्यदादिनामः इत्यनेन यः विहितः तत्र निषेधः न स्यात्। कस्य निषेधः न स्यात् सवर्णानां ग्रहणस्य निषेधः न स्यात्। नाम एषः स्वस्य सवर्णिनामपि ग्रहणं करिष्यति तर्हि स्वस्य सवर्णिनामपि ग्रहणं यदि करिष्यति एषः तर्हि सः इति प्रयोगसन्दर्भे अस्माभिः यत् पठितं तद् इत्यत्र दकारस्य स्थाने अ इत्येव भवति। समीचीनं। तर्हि सः स्वस्य दीर्घस्यापि ग्रहणं कुर्यात्। कुतः सवर्णत्वात्। एवं किल। यथा एषः तु प्रत्ययः नास्ति एषः तु आदेशः अस्ति। निषेधस्तु प्रत्ययसन्दर्भे एव तर्हि प्रवर्तेत आदेशसन्दर्भे न प्रवर्तेत। अतः दीर्घस्यापि अत्र भेदः स्यात् दीर्घस्यापि आदेशः अत्र स्यात्। तथा चेत् तदेव सर्वाणि कार्याणि कृत्वा सत्वम् आत्वम् अपि कृत्वा नाम दकारस्य स्थाने आ इति स्यात्। साः इत्यपि कश्चन प्रयोगः स्यात् पुल्लिङ्गे प्रथमविभक्तेः एकवचने यत्तु अनिष्टं नापेक्षितम्। एवमेव प्लुतस्यापि ग्रहणं कुर्यात्। सः इत्यपि अनिष्टः प्रयोगः कश्चन स्यात्।
परन्तु तन्नापेक्षितम्। अतः अत्र प्रत्ययशब्देन भवद्भिः प्रत्ययार्थः न ग्राह्यः, तस्य अस्ति कश्चन विशिष्टः अर्थः। कः अर्थः तत्तु मूले स्पष्टीभविष्यति। एवमेव इदम् इष् इति पश्यन्तु, एवं खलु। तत्र पञ्चमाध्याये सूत्रं पठ्यते इदं किम् इदम् इष् इति। तस्य उदाहरणं द्रष्टव्यम् अस्माभिः। इह इति उदाहरणमस्ति। तत्र इदम् इति शब्दात् ह इति प्रत्ययः भवति। इदं ह इत्यवस्थायाम् इदम् इति यः शब्दः भवति तस्य समग्रस्य शब्दस्य स्थाने इष् इति आदेशः भवति। इष् इत्यस्य इ इति अवशिष्यते। अतः इ ह मेलनेन इह सुप्रत्ययः आयाति। अव्ययादाप्सुपः अव्ययम् इदम् अस्ति इति कृत्वा सु इत्यस्य लोपः एव भवति, इह इति अवशिष्यते। एवं किल। अतः इह इत्यत्र नाम तत्र अप्रत्ययः इत्यत्र कस्यचित् प्रत्ययस्य अण् अच् इत्यादि कृदन्तेषु कृत्सु अथवा तद्धितेषु पठितानां प्रत्ययानामेव ग्रहणं स्यात्। तर्हि अत्र इदम् इति शब्दस्य स्थाने यः इष् कृतः नाम इ इति कृतः तस्य ग्रहणं यदि न स्यात् निषेधाय, तर्हि अयम् इ अपि स्वस्य दीर्घानाम् अथवा प्लुतानां भेदानां ग्रहणं कुर्यात् ग्रहणकशास्त्रबलेन। कुतः? यतः अणुदित्सवर्णस्य चा प्रत्ययः इत्यत्र विधानमपि अस्ति, कश्चन निषेधोऽपि उक्तः अस्ति, विषयद्वयमस्ति अत्र इति स्मर्तव्यं। नाम अण स्वस्य सवर्णिनां ग्रहणं कुर्यात्, परन्तु कीदृशः अण? अविधीयमानः अण। विधीयमानः नाम केनचन सूत्रेण विधीयमानः अण तु स्वसवर्णिनां निषेधं न कुर्यात् इत्युक्तं वर्तते। इष् तु विधीयमानम् अस्ति। केन विधीयमानं वर्तते? इदम् इष् इत्यनेन सूत्रेण विधीयमानं वर्तते, आदेशभूतं च वर्तते। एवं किल। अतः अत्र यदि प्रत्ययस्य शास्त्रीयः प्रत्ययार्थः स्वीक्रियेत अण् अच् नाम कर्मण्यण् इत्यनेन यः अण् प्रत्ययः विधीयते, अचो यत् तत्र नन्दिग्रहि पचादिभ्यो ल्युणिन्यचः इत्यनेन यः अच् प्रत्ययः विधीयते, तादृशः यदि प्रत्ययः अत्र गृहीतः नाम सः अर्थः यदि अत्र स्वीकृतः, तर्हि प्रत्ययरूपस्य एव तत्र निषेधः स्यात्। एतेषां विधीयमानानाम् आदेशरूपाणां ग्रहणं न स्यात् निषेधपक्षे। तर्हि एषः इष् यस्य इषः इ इति अवशिष्टः वर्तते, शकारस्य तत्र इति संज्ञा भवति, लोपः भवति। तर्हि एषः इष् नाम अस्य इषः अयम् इकारः इ सवर्णिनः दीर्घभेदस्यापि ग्रहणं कुर्यात्। तेन अत्र नाम इह इति प्रयोगः अपि स्यात्, पक्षे सवर्णग्रहणसामर्थ्यात् ईह इत्यपि प्रयोगः स्यात्। कुतः? सवर्णिनः ग्रहणं भवति, अतः प्लुतयुक्तः अपि तत्र प्रयोगः स्यात्। कः? ईह। एतत् ईह ईह इति प्रयोगद्वयम् अनिष्टतया लभ्येत, अतः एतत् प्रयोगद्वयं नापेक्षितम् इति कृत्वा अत्र प्रत्ययशब्दस्य कश्चन विशिष्टः अर्थः आदौ अस्माभिः ज्ञातव्यः। समीचीनम्। अतः कथयति, किं कथयति पश्यन्तु, पुनः पङ्क्तिं पठन्तु। प्रत्ययशब्दस्य अणादि प्रत्ययपरत्वे नाम अणादिप्रत्ययपरतया यदि स्वीकारः स्यात्, तर्हि त्यदादिनामः इदमिष इत्यादीनां पर्युदासः न स्यात्। एवं रीत्या पङ्क्तिम् अवगच्छन्तु। नाम एतेषां निषेधः न स्यात् इति। यः निषेधः अप्रत्ययः इत्यत्र उक्तः वर्तते इत्यतः व्याचष्टे, अतः व्याख्याति। नाम आदौ प्रत्ययशब्दम् एव व्याख्याति, सूत्रार्थं तु पश्चात् कथयिष्यति। कः नाम प्रत्ययः? अत्र प्रत्ययशब्देन भवन्तः किं गृह्णीयुः? को नाम प्रत्ययः? एतदेव आदौ अवगच्छन्तु इति। किं व्याचष्टे? व्याचष्टे अर्थात् व्याख्याति। किं व्याचष्टे?
प्रतीयते इति। मूले पश्यन्तु किमुक्तं, प्रत्यय इत्यस्य डेफिनेशन् मूले उक्तं, किमुक्तं, प्रतीयते विधीयते इति प्रत्ययः। समीचीनं। प्रतीयते इत्यस्य अर्थः कः? विधीयते इति। प्रतीयते अर्थात् विधीयते, यस्य विधानं क्रियते सः अत्र प्रत्ययः। एवं किल? तत्र प्रति इति उपसर्गपूर्वकत्वात् इणगतौ इति धातोः तत्र प्रत्यय, तत्र अच प्रत्यये सति प्रत्यय इति प्रति अयः प्रत्ययः। एवं रीत्या प्रत्ययशब्दः सिद्धः भवति। तस्य एव तत्र क्रियापदत्वेन यदा व्यवहारः क्रियते, धातुं स्वीकृत्य क्रियापदत्वेन यदा तस्य अर्थः उच्यते तदा अर्थः एवमुच्यते। कथमुच्यते? प्रतीयते विधीयते इति प्रत्ययः। प्रतीयते अर्थात् विधीयते नाम यस्य विधानं क्रियते सः अत्र भवद्भिः प्रत्ययः ग्राह्यः इत्यर्थः। एवं किल? एतदस्ति उच्यमानं। तर्हि प्रकृते कर्मण्यण् इत्यनेन सूत्रेण यः अण् इति प्रत्ययः क्रियते सः वा, अथवा तदेव अच् इति कश्चन प्रत्ययः सः वा, अथवा अन्यान् अपि चिन्तयितुं भवन्तः शक्नुवन्ति। एषः अस्ति यथा सु प्रत्ययः, औ प्रत्ययः, जस् प्रत्ययः, अथवा तिप् तस् झि, एते प्रत्ययाः न गृह्यन्ते। एते प्रत्ययाः अत्र प्रत्ययशब्देन न गृह्यन्ते, परन्तु यस्य सूत्रेण विधानं क्रियमाणम् अस्ति सः कश्चन प्रत्ययः वा भवतु, अथवा कश्चन आदेशो वा भवतु, आगमः वा भवतु, यः कोऽपि वा भवतु, सर्वविधस्यापि अत्र ग्रहणं भविष्यति। तस्य विधीयमानता स्यात्, तावदेव। समीचीनम् इति एतावत् उक्तवान्। नाम प्रत्ययशब्दस्य अर्थम् उक्तवान्। ततः कथयति उत् इत् यस्य, इदानीम् उदित् इत्यस्यापि बोधं कथयति। आदौ अप्रत्ययः इत्यस्य विग्रहं बोधितवान्। नाम अप्रत्ययस्य इत्यस्य विग्रहः सरलः एव इति कृत्वा पूर्णतया न उक्तवान्, परन्तु तत्र विद्यमानस्य प्रत्यय इति शब्दस्य अर्थम् उक्तवान् व्याख्याता अपि। ततः अग्रे तस्य विग्रहः तु अस्माभिः स्वयम् अवगन्तव्यः। न प्रत्ययः अप्रत्ययः। प्रत्ययः नाम कः? यः विधीयते, यः प्रतीयते। प्रतीयते अर्थात् विधीयते, यस्य विधानं क्रियते। केन विधानं क्रियते? केनापि सूत्रेण, शास्त्रेण विधानं क्रियते, सः अत्र प्रत्ययः इति शब्देन ज्ञातव्यः। न तु अण् अच् सु औजस् इत्यादयः प्रत्ययाः। ते अपि यदि विहिताः वर्तन्ते, परन्तु ते एव इति न। यस्य कस्यापि, सः आदेशो वा भवतु, आगमः वा भवतु, यथा त्यदादिनामः इत्यनेन अह इति, अथवा तत्र इदम् इष् इत्यनेन इष् इति, एतेषामपि तत्र प्रत्ययः इति व्यवहारः। कुतः? यतः ते विधीयमानाः वर्तन्ते, विधानं तेषां क्रियमाणं वर्तते। अतः येन केन सूत्रेण यत्किमपि अत्र विधीयमानम् अस्ति यदि, तर्हि सः प्रत्ययः इति अवगन्तव्यम्। इति विशिष्टः अर्थः कश्चन अत्र प्रत्ययशब्दस्य अस्माभिः ज्ञातव्यः। तदेव च बुद्धौ स्थापनीयः, स एव च अर्थः बुद्धौ स्थापनीयः। समीचीनम्। उदित् इति अपरम् एकं समस्तपदं वर्तते सूत्रे। तस्य समस्तपदस्य विषये कथयति, तस्य विग्रहं करोति। कथं करोति पश्यन्तु। उत् इत् यस्य सः उदित्। उत् उत् इत्यत्र तपरकरणम् अस्ति। तत्र तपरकरणस्य विशेषेण फलं तु अग्रे ज्ञास्यते। उत् अर्थात् उ इति वर्णः। एवं किल? उत् अर्थात् उ इति वर्णः। तर्हि उत् अर्थात् उ इति ह्रस्व उकारः इत् अस्ति येषाम्। इत् कः भवति इति अस्माभिः पूर्वं ज्ञातम् एव वर्तते, हलन्त्यम् इत्यत्र। उ इत् अस्ति येषां ते भवन्ति उदितः इति अस्माभिः पठितमेव। नैव, इति विग्रहः अत्र दृश्यमानः वर्तते। तर्हि ते के इति मूले स्वयमेव वक्ष्यति। कूचु टुतु पु इत्यादिः। कु इत्यस्य उकारः इति संज्ञकः भवति, अतः कु इति उदित् अस्ति। चु इत्यस्यापि उकारः इति संज्ञकः भवति, अतः चु इति उदित् इत्युच्यते।
एवमेव तृतीयः उदित् अस्ति टु, चतुर्थः उदित् अस्ति तु, पञ्चमः उदित् अस्ति पु। एते सर्वेपि उदितः वर्तन्ते। समीचीनम्। अग्रे कथयति, चकारात् स्वं रूपम् इत्यतः स्वम् इति अनुवर्तते। एवं खलु, नाम सूत्रे च इति वर्णः पठितः खलु। तत्र अष्टाध्यायीं यदि भवन्तः पश्यन्ति, ऊनसप्ततितमं सूत्रं वर्तते किल, अणुदित्सवर्णस्य च प्रत्ययः। ततः पूर्वं सूत्रक्रमं यदि पश्यन्ति, ततः पूर्वम् एकं सूत्रं दृश्यते, पूर्वसूत्रेषु एकं सूत्रं दृश्यते, स्वं रूपं शब्दस्य शब्दसंज्ञा। तस्मात् सूत्रात् स्वम् इति अनुवर्तते इति कथयति। तच्च षष्ठ्यन्ततया विपरिणम्यते। तस्य षष्ठ्यन्ततया अत्र विपरिणामः भवति इत्यर्थः इति कथयति। यद्यपि सूत्रार्थे सः स्व इति शब्दः एतेन व्यवहृतः वा न वा ग्रन्थकारेण तत्तु द्रष्टव्यं। समीचीनं। तर्हि षष्ठ्यन्ततया विपरिणम्यते, नाम तत्र स्वम् इति प्रथमान्ततया वर्तते, अत्र षष्ठ्यन्ततया तस्य स्वीकारः अस्माभिः क्रियते इत्यर्थः। अग्रे कथयति, तदाह किम् आह, नाम सूत्रार्थमाह किम् आह अविधीयमान इत्यादिना। पश्यन्तु इदानीं मूले सूत्रार्थम्। अविधीयमानः अण्, तत्र अप्रत्ययः इत्यस्य सम्बन्धः अण् इत्यनेन सह वर्तते। नाम अण् इति विशेष्यपदं चेत् अप्रत्ययः इति विशेषणपदं वर्तते। अण् अपेक्षितः। कीदृशः अण् अपेक्षितः इत्येतत् अप्रत्ययः अण् अपेक्षितः। अप्रत्ययः इति विशेषणं वर्तते कस्य, अण् इत्यस्य। तर्हि अण् कीदृशः अण्, अप्रत्ययः अण्। अप्रत्ययः इत्यस्य कः अर्थः अस्माभिः पठितः, नाम प्रत्ययः इत्यस्य अर्थः यदि स्पष्टः अस्माकं, तर्हि अप्रत्ययः इत्यस्यापि अर्थः स्फुटः भवति। अप्रत्ययः इत्यस्य कः अर्थः, प्रत्ययः इत्यस्य कः अर्थः चेत् विधीयमानः इति अर्थः प्रत्ययः इत्यस्य। तर्हि अप्रत्ययः इत्यस्य कः अर्थः, अविधीयमानः इति अर्थः। विधीयमानः नाम सूत्रैः यस्य विधानं क्रियमाणं भवति सः विधीयमानः। यस्य सूत्रैः विधानं न क्रियमाणं भवति, सूत्रैः अथवा केनापि सूत्रेण विधानं न क्रियमाणं भवति, यथा त्यदादिनामः इदमिष इत्यादिषु अस्माभिः पठितं, तत्र त्यदादिनामः इत्यनेन अ इत्यस्य विधानं क्रियते, इदम इष् इत्यत्र इष् इत्यस्य विधानं क्रियते। तर्हि यदि तत्र सूत्रैः विधानं न कृतं भवति यस्य अणः, तादृशः अण् अत्र ग्राह्यः। अतः अण् इत्यस्य अन्वयः अप्रत्ययः इत्यत्र वर्तते, अथवा अप्रत्ययः इत्यस्य अन्वयः अण् इत्यत्र वर्तते, अथवा सरलया भाषया मया उक्तमेव अप्रत्ययः इति अण् इत्यस्य विशेषणं भवति। अतः सूत्रार्थः एवम् आगच्छति, अविधीयमानः अण् इति। एवं किल, अविधीयमानः अण् उदित् च। सूत्रार्थं पश्यन्तः सन्ति भवन्तः इति अहं भावयामि, विश्वसिमि। तर्हि अविधीयमानः यः अण् उदित् च, एवं किल। उदितः के, तदपि ज्ञातं, पञ्च उदितः पठिताः। सवर्णस्य संज्ञा स्यात्, नाम सवर्णस्य संज्ञा नाम बोधकः अथवा ग्राहकः भवति इत्यर्थः। अपि च व्याख्यात्रा तत्र उक्तं स्वम् इत्यपि अनुवर्तते, स्वस्यापि बोधकः भवति। स्वस्य तु भविष्यत्येव, स्वस्य यदि न स्यात्, सवर्णिनामेव ग्राहकं यदि स्यात् सः अण्, तर्हि किं प्रयोजनम्, अनिष्टता एव प्रसरिष्यति। अस्तु, तर्हि अविधीयमानः अण् उदित् च सवर्णस्य संज्ञा नाम बोधकः अथवा ग्राहकः भवति इति अर्थः अत्र ग्राह्यः। नाम एतेन तदेव अ इ उ इति एतादृश्यः एव संज्ञाः सम्पद्यन्ते, परन्तु ताः संज्ञाः विशिष्टाः संज्ञाः भवन्ति, ग्रहणकसंज्ञाः ताः भवन्ति। ग्रहणं कुर्वन्ति केषां, स्वसवर्णिनां।
यङ्कमपि आत्मसदृशं पश्यन्ति, आत्मसदृशं के भवन्ति एतेषां, येषां यैः सह एतेषाम् उच्चारणस्थानसाम्यं प्रयत्नसाम्यं च भवति, तेषां ग्रहणं कुर्वन्ति यत्र कुत्रापि पश्यन्ति। परन्तु तत्र अपेक्षा अस्ति, नाम एतेषां विधानं न कृतं स्यात्, अविधीयमानः स्युः एते अणवर्णाः इति। अणकः, अण अत्र प्रत्याहारः, कीदृशः सः अण, अविधीयमानः अण। अविधीयमानः इति अर्थः कुतः लब्धः, अप्रत्ययः इत्यस्मात् लब्धः। तत्र प्रत्ययः इत्यस्य शब्दस्य यस्य विधानं क्रियते, यः विधीयते, सः प्रत्ययः भवति इति अस्माभिः स्पष्टता कृता एव। समीचीनम् इति सूत्रस्य अर्थः। अत एव सूत्रस्य उदाहरणानि अस्माकं पुरतः सन्ति एव। तत्र वयं जानीमः यत् तत्र अकारादयः, अय्युण् इत्यत्र अकारादयः ये वर्तन्ते ते स्वस्य दीर्घादीनामपि ग्रहणं कुर्वन्ति, अतः तत्र 18 भेदाः गृहीताः भवन्ति। अथवा प्रसिद्धम् उदाहरणं स्वीकर्तुं शक्यते, अस्माभिः पूर्वमपि चर्चितं, दण्डाढकं, दण्ड आढकम् इति। एवं खलु, तत्र अकः सवर्णे दीर्घः इत्यनेन सवर्णत्वं खलु विधीयते। अतः दण्ड इति सोऽपि विवृतः भवति, परतः विद्यमानः अपि आकारः विवृतः भवति, अतः मिथः तत्र सवर्णसंज्ञा भवति। सवर्णत्वेन दण्डाढकमिति रूपं लभ्यते। आम्, परन्तु तस्य अत्र सङ्गतिः नास्ति, अतः तस्य अणुदिसवर्णस्य इति तद् उदाहरणं भवितुं नार्हति। एतेव इमानि एव उदाहरणभूतानि सन्ति। कानि? तत्र यथा अयुण् मानः, अयुण् इत्यत्र विद्यमानः अवर्णः स्वस्य सर्वेषामपि वर्णानां ग्रहणं करोति इति। आम्, प्रसिद्धम् उदाहरणं तु अस्य भवद्भिः तत्र अग्रे पठिष्यते। तत्र यथा मालीकरोति इति किञ्चन उदाहरणम्। अमालां मालां करोति। ध्यानेन शृण्वन्तु, अत्रैव विषयः स्पष्टः भवति। दण्डाढकमिति मम बुद्धौ आगतमासीत्, परन्तु तद् नास्ति उदाहरणम्। अस्य उदाहरणं वर्तते मालीकरोति इति। अमालां मालां करोति, माली करोति, माली भवति इत्यपि भवितुमर्हति। तत्र अभूततद्भावार्थे कृभ्वस्तियोगे सम्पद्यकर्तरि च्विः इति एकं सूत्रं वर्तते, तेन सूत्रेण चि प्रत्ययः क्रियते। माला इति शब्दात् च्वि प्रत्ययः, माला च्वि करोति इति भवति स्थितिः। तर्हि तत्र एकं सूत्रं वर्तते, अस्य चौ इत्यनेन सूत्रेण च्वि प्रत्यये परतः अस्य अर्थात् अकारस्य ईत्वं विधीयते, दीर्घ ईकारः विधीयते। तर्हि सूत्रे तु तत्र किमुक्तम्, अस्य इति उक्तं, नाम अकारस्य। परन्तु माला इत्यत्र कः वर्तते, लकारात् परः कः कीदृशः दृश्यते स्वरः, आ इति स्वरः तत्र दृश्यते। स च स्वरः दीर्घः वर्तते न वा? सः स्वरः दीर्घः वर्तते, परन्तु सूत्रेण किमुच्यते, अस्य च्वौ। सूत्रे तु अस्य, अस्य नाम अकारस्य, सः अकारः तु ह्रस्वः। अतः तत्र ह्रस्वः यः अकारः तत्र नाम तेन अस्य चौ इत्यत्र विद्यमानेन ह्रस्वेण अकारेण तस्य दीर्घस्यापि भेदस्य ग्रहणं भवति। अतः माला इत्यत्र विद्यमानः यः दीर्घः आकारः, तस्य आकारस्य ईत्वं भवति। अतः माली करोति, मेलन च्वि इत्यस्य सर्वलोपः भवति, माली करोति इति रूपं सिद्ध्यति। यथा अशुक्लं शुक्लं करोति, शुक्ली करोति, तत्र तु क्लेशः नास्ति। तत्र शुक्ल इति लकारात् परः कः वर्णः वर्तते, अ इति वर्णः वर्तते।
तस्य अ इति वर्णस्य स्थाने अस्य चौ इत्यनेन ईत्वं विधीयते। कुतः? यतः सः अ तत्र वर्तते, परन्तु अत्र संशयः जायते। नाम माली करोति इत्यत्र अमालां मालां करोति इति विग्रहानन्तरं माला करोति इति, माला स्वीकरोति इति या स्थितिः लभ्यते, तत्र माला इत्यत्र लकारोत्तरवर्ती यः आवर्णः वर्तते तस्य दीर्घः स्यापि अस्य चौ इत्यनेन कथम् ईकारादेशः स्यात्? कुतः? यतः तेन विधीयमानः यः आदेशः सः तु अस्य उच्यते, अर्थात् अकारस्य उच्यते, न तु आकारस्य उच्यते। इति चेत् अणुदित्सवर्णस्य च प्रत्ययः इत्यनेन सूत्रेण तस्य आकारस्य स्थाने अपि ईत्वं भवति, माली करोति इति रूपं सिद्ध्यति। विस्तरेण तु वयम् अग्रे पठिष्यामः। सद्यः इदम् उदाहरणं भवन्तः सामान्येन बुद्धौ स्थापयन्तु। नाम अणुदित्सवर्णस्य च प्रत्ययः इत्यस्य प्रयोजनं माली करोति इत्यादिषु। अन्यानि अपि बहूनि प्रयोजनानि अस्माकं दृष्टिपथे आगमिष्यन्ति। तानि यथा यथा प्रयोजनानि नाम उदाहरणानि दृष्टिपथे आगमिष्यन्ति, तानि यथा यथा यत्र यत्र च आगमिष्यन्ति तत्र तत्रैव वयं द्रक्ष्यामः। अस्तु, उदितः उदाहरणं तु प्रसिद्धं, यथा चुटु चवर्ग, तत्र चु टु चु इत्यनेन समग्रः चवर्गः गृह्यते, टु इत्यनेन समग्रोऽपि टवर्गः गृह्यते, सर्वेपि टवर्गवर्णाः गृह्यन्ते। अतः तेषां टवर्गवर्णानां च तत्तत् स्थाने इतुसंज्ञा भवति इत्यर्थः। तस्यापि भिन्नानि तत्र विभिन्नम् अनेकं च प्रयोजनं वयम् अग्रे अनुपदमेव द्रक्ष्यामः। अतः अत्र मूले तावत् उदाहरणं न दत्तं, परन्तु मया भवतां पुरतः एकमेकम् उदाहरणमत्र उपस्थापितम्। अचिरेण उदाहरणानि पर्याप्तानि अग्रे आगमिष्यन्ति, परन्तु सूत्रं, तस्य अर्थः, सामान्येन कस्मिंश्चित् उदाहरणे प्रवृत्तिः इति तु अस्माभिः अवगन्तव्यम् एव। समीचीनम्। अपि च त्यदादिनामः इदमैष इत्यत्र तु अस्माभिः प्रतिषेधविषये चिन्तनं कृतम्। अस्तु, अपि च अस्य चौ इत्यत्र इदं न चिन्तयन्तु भवन्तः। नाम अस्य इत्यत्र अकारः विधीयमानः अस्ति, न अकारः विधीयमानः नास्ति। अस्य चौ इत्यनेन तु अकारस्य ईत्वं भवतु, अकारस्य ई भवतु इति उच्यमानं वर्तते। अतः विधानं तत्र अस्ति ईत्वं, न तु अत्वं विधानम् अस्ति। अत्वं तत्र तु षष्ठ्यन्तं तद्पदम् अस्ति, नाम अकारस्य भवतु इति। सः च अकारः विधीयमानः नास्ति। अतः तादृशी शङ्का यदि जायेत तस्याः एवं समाधानम् अवगन्तव्यम्। अस्तु, आम्, अग्रे किं कथयति? अस्तु, सूत्रार्थः दृष्टः अस्माभिः। व्याख्यात्र अग्रे किम् उच्यमानं वर्तते? अणिति पूर्वेण परेण वा प्रत्याहारः, अण इति पूर्वेण परेण वा प्रत्याहारः इति संशये निर्धारयति। इदानीं सूत्रे उक्तम् अविधीयमानः अण उदिच्च सवर्णस्य संज्ञा स्यात् इति खलु उक्तम्। तर्हि अत्र कः अण? अत्र अणप्रत्याहारस्य द्विधा सिद्धिः भवितुम् अर्हति खलु। एकः अणप्रत्याहारः तावत् तत्र अयुण् इत्यत्रैव सिद्ध्यति। तत्र तु त्रयः एव वर्णाः अन्तर्भवन्ति। के? अ इति वर्णः, इ इति वर्णः, उ इति च वर्णः। समीचीनम्। अतः सः अण इति प्रत्याहारः ग्राह्यः वा, अथवा अयुण् इत्यस्य अकारादारभ्य लण् इत्यस्य णकारं यावत् एकः प्रत्याहारः ग्राह्यः वा? तर्हि प्रत्याहारसूत्रेषु द्वौ णकारौ इतुसंज्ञकौ स्तः। एकः तत्र पूर्वणकारः वर्तते, एकः परणकारः वर्तते। तत्र पृच्छति व्याख्याता, पश्यन्तु अस्मिन्नेव सूत्रेण किं कथयति? अणिति पूर्वेण परेण वा, नाम
पूर्वेण णवर्णेन वा अथवा परेण णवर्णेन वा प्रत्याहारः अत्र ग्राह्यः इति संशयः जायते खलु यदा अध्येता पठन् भवति। इति संशये निर्धारयति, नाम एतादृशे संशये जाते निर्धारणं करोति। किं करोति? अत्रेति मूले उक्तं खलु, मूले पश्यन्तु, अत्र अण् परेण णकारेण, अत्र यः अण् अस्ति सः परेण णकारेण स्वीक्रियते, न तु पूर्वेण णकारेण इति। नाम लण् इत्यस्य सूत्रस्य णवर्णं यावत् अत्र वर्णाः गृहीताः भवन्ति, ऐयुरुलृ एव यौ। ततः तत्र हयव हयवर ल एतावन्तः वर्णाः अत्र लणप्रत्याहारे अन्तर्भवन्ति इति अवगन्तव्यम् इत्यर्थः। समीचीनं। कथयति अस्मिन् व्याख्याताग्रे कथयति अस्मिन्नेव सूत्रे अण् परेण णकारेण इति। नाम समग्रायामपि अष्टाध्याय्याम् एकं सर्वदा स्मरन्तु, समग्रायामपि अष्टाध्याय्याम् अण् प्रत्याहारः परेण णकारेण यदि क्वापि गृह्यते तर्हि तदर्थं सूत्रं वर्तते एतद् अणुदित्सवर्णस्य चा प्रत्ययः इति। अणुदित्सवर्णस्य चा प्रत्ययः इत्यस्मिन् सूत्रे एव तत्र अण् प्रत्याहारः अयुण् इत्यतः अकारादारभ्य लण् इत्यस्य ण इति वर्णं यावत् गृह्यते इत्यर्थः। समीचीनम्। अन्यत्र सर्वत्रापि तत्र कथयति अग्रे, किं कथयति? इतरत्र नाम अन्यत्र कुत्र इति चेत् अणोप्रगृह्यस्यानुनासिकः इति एकं सूत्रमग्रे पठिष्यते इत्यादौ। नाम एवं रीत्या अन्यत्र बहूनि सूत्राणि तादृशानि अस्माकं दृष्टिपथे आगमिष्यन्ति येषु अण् इति पठितः वर्तते। यथा ढ्रलोपे पूर्वस्य दीर्घोणः इति एतादृशेषु सूत्रेषु सर्वत्रापि पूर्वेण इत्यर्थः। नाम पूर्वेण णकारेण तत्र गृह्यते इति। अत्र तु परेण णकारेण अण् प्रत्याहारः ग्राह्यः। समीचीनं। तर्हि तत्र मनसि जिज्ञासा जायते इतोपि। का जिज्ञासा? नाम अणुदित्सवर्णस्य चा प्रत्ययः इत्यस्मिन् सूत्रे अण् इति परेण णकारेण ग्राह्यः, अन्यत्र तु पूर्वेण णकारेण ग्राह्यः इति उच्यते। अत्र किं विनिगमकं? किं सूत्रकारेण तादृशः नियमः कश्चन विशिष्टः उक्तः वा इति जिज्ञासा जायते वा न वा? इति चेत् अस्याः जिज्ञासायाः उपशमनार्थं कथयति व्याख्याता अग्रे। किं कथयति पश्यन्तु। अत्र च नाम एतादृशनिर्धारणे, नाम कीदृशनिर्धारणे? नाम अणुदित्सूत्रे एव तत्र अण् इति परेण णकारेण, अन्यत्र सर्वत्र पूर्वेण णकारेण इति एतादृशनिर्धारणे च आचार्यपारम्पर्योपदेशरूपं व्याख्यानमेव शरणम् इति। नाम अस्मदाचार्याः ये वर्तन्ते, आचार्यशब्देन अत्र तदेव पाणिन्याचार्यः अपि गृहीतुं शक्यते। तस्य पारम्पर्योपदेशः यः वर्तते, नाम परम्परया यः उपदेशः अस्माकं कृते लब्धः वर्तते, तदुपदेशरूपं व्याख्यानमेव शरणं भवति। व्याख्यानं कथं क्रियते? इति चेत् आचार्यस्य व्यवहारं दृष्ट्वा, शास्त्रगतं व्यवहारं दृष्ट्वा, अपि च प्रयोगान् दृष्ट्वा। तत्र यदि वयम् अन्यत्रापि तत्र सर्वत्र परेण णकारेण अणः ग्रहणं कुर्याम, अनिष्टाः प्रयोगाः लभ्यन्ते। अणुदित्सवर्णस्य चा प्रत्ययः इत्यत्र यदि पूर्वेण एव णकारेण अण् प्रत्याहारस्य ग्रहणं कुर्याम तर्हि अपेक्षिता या व्यवस्था सा न लप्स्यते। यतः अग्रे यवल तत्र एतेषामपि कश्चन भेदः भवति। तर्हि एते यवलाः अपि
स्वस्य सवर्णिनः ग्रहणं यथा कुर्युः सन्धिकार्यादिषु तदर्थम् एतेषामपि तत्र अणप्रत्याहारे अन्तर्भावस्य अपेक्षा वर्तते। सः सर्वोऽपि विषयः अग्रे गच्छता कालेन भवतां स्पष्टः भविष्यति। तर्हि सद्यः अत्र व्याख्यानबलात् अस्माभिः ज्ञायते यत् समग्रायाम् अष्टाध्याय्यां परेण णकारेण अण इति प्रत्याहारः यदि क्वचित् गृह्यते तर्हि सः प्रत्याहारः अणुदित्सवर्णस्य च प्रत्ययः इति एतस्मिन् सूत्रे एव गृह्यते, नान्यत्र। एवं किल? अपि च एतत् सूत्रं विहाय अन्यत्र सर्वत्रापि अण इति प्रत्याहारः पूर्वेण एव णकारेण अय्युण् तावदेव त्रयः एव वर्णाः तत्र अन्तर्भवन्ति इत्येव अस्माभिः ज्ञातव्यम्। समीचीनम्। अस्तु, तर्हि तत्र अग्रे किं कथयन्नस्ति व्याख्याता तत् पश्यामः। एवञ्च अणुदितसूत्रेण अनेन अकारादिभिः चतुर्भिः दीर्घप्लुतानाम् इव सवर्णभूतहकारादीनाम् अपि ग्रहणात् अच्त्वात् तेषु परेषु इकारस्य यणादिकं स्यात् इति नाज्झलौ इति प्रतिषेधः आवश्यकः इति स्थितम्। अवगम्यते वा न वा? आरम्भात् बहुभिः अवधानेन सर्वोऽपि विषयः श्रुतः वर्तते, अतः अस्याः पङ्क्तेः अर्थावबोधाय तु क्षणात्मकः कालः एव अपेक्षितः। पश्यन्तु किं कथयति। एवञ्च अणुदितसूत्रेण अनेन नाम ग्रहणकसूत्रेण अनेन अकारादिभिः चतुर्भिः, एवं किल? अ इ उ ऋ एते अकारादयः चत्वारः ये वर्तन्ते, दीर्घप्लुतानाम् इव, एवं खलु? एतैः स्वस्वदीर्घप्लुतानां ग्रहणं क्रियते यथा, कथयति अग्रे, तथा सवर्णभूतहकारादीनामपि, नाम एतेषां ये सवर्णिनः सन्ति हकारादयः, हरति शीतलं सान्द्रं षष्ठम् इत्यादिषु, तेषाम् अपि अकारादि चतुर्भिः, अकारादयः चत्वारः के? तत्र सा पङ्क्तिः पूर्वं सा विवक्षिता का? पूर्वं गच्छन्तु। नाज्झलौ इत्यतः साक्षात् प्राक्तनीं पङ्क्तिं पश्यन्तु। अकारहकारयोः, इकारशकारयोः, ऋकारशकारयोः, लुकारशकारयोः, एते चत्वारः गृहीताः। अ इ ऋ लृ एते चत्वारः विवक्षिताः। मया पूर्वं किमुक्तम्? अ इ उ ऋ इति। न तन्न। यः विचारः आरब्धः सः विचारः नाज्झलौ इत्यतः पूर्वं यदुक्तम् अकारहकारयोः इत्यादि, ते चत्वारः अत्र ग्राह्याः। समीचीनं? तर्हि पुनः पश्यन्तु। अकारादिभिः चतुर्भिः नाम अ इ ऋ लृ इत्येतैः दीर्घप्लुतानामिव, नाम यथा दीर्घप्लुतानां ग्रहणं क्रियते तद्वत्, लृवर्णस्य तु दीर्घः न भवति इति अत्र स्मरन्तु, परन्तु अन्येषां तु भवति, प्लुतस्तु भवति। प्लुतानाम् इव सवर्णभूतहकारादीनामपि, नाम एतेषां सवर्णभूताः सन्ति ये हकारादयः, ते हकारादयः अपि तत्रैव पठिताः अस्माभिः, अकारहकारयोः, इकारशकारयोः। अतः सवर्णभूतहकारादीनामपि ग्रहणात् केन? अणुदितसवर्णेन, अणुदितसूत्रेण इत्युच्यते, न तु लक्षणया इति। उद्ग्रन्थस्थः विचारः यः आरब्धः आसीत् पूर्वं, नाम का लक्षणा? सा निरूढलक्षणया अत्र ग्रहणं भवति इति, तथा न उच्यमानं वर्तते। सः उद्ग्रन्थस्थः विचारः उद्ग्रन्थे एव स्थापनीयः भवतु। नाम सद्यः अत्र अयमेव सिद्धान्तः बुद्धौ भवतु यत् अणुदितसवर्णस्य चाप्रत्ययः इत्यनेन सूत्रेण एव तत्र सवर्णानां ग्रहणं भवति इति। समीचीनं? कथयति हकारादीनामपि ग्रहणात् अच्त्वात्, नाम तेषां ग्रहणं भवति चेत् तेषु अपि अच्त्वं सङ्क्रान्तं भवति। अच्त्वं नाम तदेव स्वरत्वम्। अच्त्वात् तेषु परेषु, नाम तदेव हकारादिषु परेषु, हरति शीतलं षष्ठं सान्द्रम् इत्येतेषु परेषु तत्र
इकारस्य नाम दधि इत्यत्र विद्यमानस्य इकारस्य यणादिकं स्यात् नाम यणादीनि कार्याणि आदिशब्देन तु दीर्घोऽपि ग्राह्यः इति यथा अस्माभिः दधि हरति इत्यत्र दृष्टं तदेव कार्यं सर्वमपि स्मारयन् अस्ति अत्र यणादिकं स्यात् इति नाज्झलौ इति प्रतिषेधः आवश्यकः इति स्थितं नाम नाज्झलौ इति निषेधः यः उक्तः अचां हरां च मिथः सवर्णसंज्ञा न भवति इति प्रतिषेधः यः उक्तः सः आवश्यकः इति स्थितम् इति तत्र सिद्धान्तः एवं रीत्या अस्माभिः ज्ञातव्यः भवति इत्यर्थः। अतः एतावान् विचारः यः आरब्धः आसीत् कुतः क्व आरब्धः आसीत् तुल्यास्य प्रयत्नं सवर्णम् इत्यतः विचारः आरब्धः वर्तते। आदौ सवर्णसंज्ञा उक्ता ततः स्थानानि उक्तानि ततः प्रयत्नाः उक्ताः ततः तत्र सवर्णसंज्ञायां जातायां का आपत्तिः जायमाना वर्तते तदुक्तं पुनः तत्र केन सूत्रेण कस्य सूत्रस्य साहाय्येन तत्र अनिष्टता जायमाना वर्तते इति चेत् तद् अणुदित्सूत्रमपि व्याख्यातं ततः तत्र आहत्य नाज्झलौ इत्यस्य सूत्रस्य चारितार्थ्यम् इदानीम् आगत्य सर्वान्ते उच्यमानं वर्तते। यद्यपि पूर्वम् अस्माभिः दृष्टमेव परन्तु अत्र आगत्य तत्र कथ्यमानं वर्तते इति स्थितं। समीचीनं। तत्र तदेव अग्रे कथयन् अस्ति उदाहरणानि एव कथयन् अस्ति कस्य अणुदितसवर्णस्य च प्रत्ययः इत्यस्य इत्येव अवगच्छन्तु। विशेषेण उदाहरणं तु मया तत्र भवतां पुरतः अस्य चौ माली भवति माली करोति इत्यादि उदाहरणानि उपस्थापितानि एव सन्ति। कथयति अणुदित्सूत्रस्य फलमाह अणुदितसवर्णस्य च प्रत्ययः इत्यस्य सूत्रस्य किं फलं तत्फलं कथयति। किम् आह तदेवम् इति मूले उक्तं खलु कुचुटुतुपु एते उदितः इति उक्त्वा ततः परं किम् उक्तं तदेवं ततः अपि पूर्वं किम् उक्तं सा पङ्क्तिः पठ्यमाना आसीत् खलु अस्माभिः अत्राणपरेण णकारेण नाम अत्र अणपरेण णकारेण इति व्याख्यातं ततः परं कुचुटु तुपु एते उदितः इत्यस्यापि अस्माभिः व्याख्यानं कृतमेव कथम् एते उदिताः भवन्ति अपि च कथं च एते स्ववर्गीयानां ग्रहणं कारयन्ति। ततः कथयन् अस्ति तदेवं नाम अणुदितसवर्णस्य च प्रत्ययः इत्यस्य सूत्रस्य फलं किम् एतेन साध्यते तदुच्यते। यद्यपि ज्ञातमेव परन्तु इतोपि उदाहरणानि अग्रे यच्छन् अस्ति। तदेवम् इत्यस्यैव अर्थं कथयन् अस्ति व्याख्याता किं कथयन् अस्ति पश्यन्तु। तत् इत्यनेन अर्थात् अणुदितसूत्रम् इति गृह्यते। एवम् अर्थात् वक्ष्यमाणप्रकारेण फलति इत्यर्थः। नाम एवं रीत्या इदं सूत्रम् अस्य सूत्रस्य एवं रीत्या इदं फलं भवति इत्यर्थः। समीचीनम्। किं कथयति 30 इति उपरि पश्यन्तु मूले। ततः अपि पूर्वं साक्षात् अग्रिमं विचारम् आरब्धवान् व्याख्याता ततः पूर्वं तदेवम् अ इति अष्टादशानां समुज्ञा नाम अ इत्यस्य वर्णस्य 18 भेदाः भवन्ति इति अणुदितसवर्णस्य च प्रत्ययः इति सूत्रकारणेन एव इदं सूत्रमेव तत्र अविधीयमानः यः अयुण् इत्यत्र तस्य सर्वेषामपि भेदानां ग्रहणं कारयति। अतः अणुदितसवर्णस्य च प्रत्ययः इत्यस्य सूत्रस्य कारणेन एव वयम् इदं वक्तुं शक्नुमः यत् 18 प्रकारकः वर्तते इति। परन्तु अयम् यदि केनापि सूत्रेण विहितः यदि अस्ति यथा त्यदादिनामः त्यदादिनाम् अह त्यदादिनामः तर्हि एषः कस्यापि ग्रहणं न करोति।
केवलं स्वस्य एव अस्तित्वस्य तत्र उपस्थापनं करोति तावदेव। अन्यथा साः सः इत्यादीनि अनिष्टानि रूपाणि स्युः इति उक्तमेव। समीचीनम्। इतः अग्रे अग्रिमपाठे पठिष्यामः वयं 30 संज्ञा इत्यतः आरभ्य अग्रे पठिष्यामः। सन्ति अग्रेपि विचाराः अणुदित्सूत्रसम्बद्धाः इतोपि सन्ति बहवः विचाराः। तान् विचारान् वयं क्रमशः पठन्तः गच्छामः। अद्य तावत् यः विचारः अस्माभिः अत्र कृतः तं विचारं भवन्तः सूक्ष्मतया परिशीलयन्ति इति यदि तर्हि एव अग्रिमाणां विचाराणामपि स्पष्टता भविष्यति। अद्यतनपाठस्य कृते अत्रैव विरामं दद्मः। 31 पाठः अयम् अस्माकं समाप्तिं गतः संज्ञाप्रकरणस्य। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।